जन्म बंध विनिर्मुक्ता जन्म बंध विनिर्मुक्ता पदं गच्छन्ति नामयम् पदं गच्छन्ति नामयम् यदा ते मोहकलिलम् यदा ते मोहकलिलम् बुद्धिर्व्यतितरिष्यति बुद्धिर्व्यतितरिष्यति तदा गन्धासि निर्वेदम् तदा गन्धासि निर्वेदम् श्रोतव्यस्य श्रुतस्य च श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नाते श्रुतिविप्रतिपन्नाते यदास्तास्यति निश्चला यदास्तास्यति निश्चला समाधावजला बुद्धिः समाधावजला बुद्धिः तदा योगमवाप्स्यसि तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव समाधिस्तस्य केशव स्थितधि किं प्रभाषेत स्थितधि किं प्रभाषेत किमासीद व्रजेत किं किमासीद व्रजेत किं श्री भगवानुवाच प्रजहादि यदा कामा प्रजहादि यदा कामा सर्वान् पार्थ मनोगदान् सर्वान् पार्थ मनोगदान् आत्मन्येवात्मना तुष्टः आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नमनाः दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः सुखेषु विगतस्पृहः वीदरागभयक्रोधः वीदरागभयक्रोधः स्थितधीर्मुनिरुच्यते स्थितधीर्मुनिरुच्यते यः सर्वत्रानभिस्नेहः यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभम् तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्टि नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता यदा संहरदे चायम् यदा संहरदे चायम् कूर्मोऽङ्गानीव सर्वशः कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते विषया विनिवर्तन्ते निराहारस्य देहिनः निराहारस्य देहिनः
रसवर्जं रसोभ्यस्य रसवर्जं रसोभ्यस्य परं दृष्ट्वा निवर्तते परं दृष्ट्वा निवर्तते यततो ह्यभिकौन्देय यततो ह्यभिकौन्देय पुरुषस्य विभश्चिदः पुरुषस्य विभश्चिदः इन्द्रियाणि प्रमाधीनि इन्द्रियाणि प्रमाधीनि हरन्ति प्रसभं मनः हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य तानि सर्वाणि संयम्य युक्त आसीद मत्परः युक्त आसीद मत्परः वशे हि यस्येन्द्रियाणि वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः ध्यायतो विषयान् पुंसः संगस्तेषोपजायते संगस्तेषोपजायते संगात् संजायते कामः संगात् संजायते कामः कामात् क्रोधोभिजायते कामात् क्रोधोभिजायते क्रोधात् भवति सम्मोहः क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशः स्मृतिभ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति प्रसादमधिगच्छति प्रसादे सर्वदुःखानां प्रसादे सर्वदुःखानां हानिरस्योपजायते हानिरस्योपजायते प्रसन्नचेतसो ह्याशु प्रसन्नचेतसो ह्याशु बुद्धिपर्यवधिष्ठते बुद्धिपर्यवधिष्ठते नास्ति बुद्धिरयुक्तस्य नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चायुक्तस्य भावना न चाभावयदः शान्तिः न चाभावयदः शान्तिः अशान्तस्य कुतः सुखम् अशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरदा इन्द्रियाणां हि चरदा यन्मनोनुविधीयते यन्मनोनुविधीयते तदस्य हरदि प्रज्ञा तदस्य हरदि प्रज्ञा वायुर्नावमिवाम्भसी
वायुर्नावमिवाम्भसि। तस्माद्यस्य महाबाहो, तस्माद्यस्य महाबाहो, निगृहीतानि सर्वशः, निगृहीतानि सर्वशः, इन्द्रियाणीन्द्रियार्थेभ्यः, इन्द्रियाणीन्द्रियार्थेभ्यः, तस्य प्रज्ञा प्रतिष्ठिता, तस्य प्रज्ञा प्रतिष्ठिता, या निशा सर्वभूतानां, या निशा सर्वभूतानां, तस्यां जागर्ति संयमे, तस्यां जागर्ति संयमे, यस्यां जाग्रति भूतानि, यस्यां जाग्रति भूतानि, सा निशा पश्यतो मुने, सा निशा पश्यतो मुने, आपूर्यमाणमजलप्रदिष्टम्, आपूर्यमाणमजलप्रदिष्टम्, समुद्रमावप्रविशन्ति यत्त्वद्, समुद्रमावप्रविशन्ति यत्त्वद्, तद्वत्कामायं प्रविशन्ति सर्वे, तद्वत्कामायं प्रविशन्ति सर्वे, स शान्तिमाप्नोति न कामकामी, स शान्तिमाप्नोति न कामकामी, विहाय कामान् यः सर्वान्, विहाय कामान् यः सर्वान्, पुमांश्चरति निःस्पृहः, पुमांश्चरति निःस्पृहः, निर्ममो निरहङ्कारः, निर्ममो निरहङ्कारः, स शान्तिमधिगच्छति, स शान्तिमधिगच्छति, एषा ब्राह्मी स्थिति पार्थ, एषा ब्राह्मी स्थिति पार्थ, नैनां प्राप्य विमुह्यति, नैनां प्राप्य विमुह्यति, स्थित्वा स्यामन्दकालेऽपि, स्थित्वा स्यामन्दकालेऽपि, ब्रह्मनिर्वाणमृच्छति, ब्रह्मनिर्वाणमृच्छति, ॐ तत्सद् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि।